श्रीगुरुभ्यो नमः। हरिः ओं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव वृन्दावनं केवलं तदेव लक्ष्मीपदे त्र्यङ्गस्मरान्तयोगीश्वरकृष्णोऽग्रवार्तोदमुद्रातत्त्वश्रीविजयोर्भूत्वा ध्रुवाणी तिरुमतिर्मम श्रुते सकलकल्याणं भाजनमित्रजायते पुरुषस्वयो नित्यं लाभस्तेषां जयस्तेषां गतस्तेषां पराभायेषां जीवरस्याम हृदयस्थो जनार्दन आपदां हर्तारं धातारं सर्वसम्पदां लोकाविरामं श्रीरामं भूयो भूयो नमाम्यहम्। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तिवश्यासिद्ध्यर्थं पूजितो यस्सुरासुरैः आजम्य प्राणानायम्यः केशवनाराजमाधव गोविन्द विष्णुमधुसूदन त्रिविक्रममुपेन्द्रये श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतविशाचा एते भुम्बारका एतेषामविरोधेन ब्रह्मकर्मसमारभे प्रणवस्य परब्रह्म श्रीपरमात्मा देवता दैवी गायत्री छन्द प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरों यजमानस्य समस्त यजमानस्य उपात्तादोदक्षयद्वारा नमः। यजमानस्य उपात्तादोदक्षयद्वारा श्री कोदण्ड रामचन्द्रस्वामी देवता प्रेरणया रामचन्द्र देवता प्रीत्यर्थं क्रोधी नाम संवत्सरे दक्षिणायने वर्ष श्रावणमासे शुक्लपक्षे कृष्णपक्षे मङ्गुणग्रहविशेषेण विष्टायाम् एकादशम्यां तिथौ शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे वङ्गुण लक्ष्मीवासरे एवं गुणग्रहविशेषेण विशिष्टायां शुभतिथौ अस्माकं श्रीमान् श्री श्रीमतः श्रीवत्सगोत्रोद्भवस्य नागराज शर्माणां नामधेयस्य धर्मपत्नी श्रुतिनामधेयस्य पुत्रिकाया जयन्ती नामधेयस्य सहकुटुम्बस्य सपरिवारस्य सबान्धवस्य सभातृकस्य शाश्वतबन्धुवर्गस्य यजमानस्य मनो अभीष्टबलसिद्ध्यर्थं यजमानस्य सङ्कल्पितप्रकारेण कोदण्डरामचन्द्रस्वामिदेवता कोटिरामनामजप समर्पणपूजाख्ये कर्मणि यजमानस्य गोत्रोद्भवस्य नामधेयस्य श्रीमान् श्री श्रीमतः तुङ्गुटोलगोत्रोद्भवस्य सत्यपाल रेड्डी नामधेयस्य धर्मपत्नी सुवर्णा नामधेयस्य कौण्डिन्यगोत्रोद्भवस्य शिवनारायण नामधेयस्य धर्मपत्नी कार्तीका नामधेयस्य इनकुलगोत्रोद्भवस्य चिन्तलूरि वंशोद्भवस्य श्रीधर नामधेयस्य सुजाता नामधेयस्य धर्मपत्नी समेतस्य सुसलगोत्रोद्भवस्य गुण्डवंशोद्भवस्य अमरनाथ नामधेयस्य धर्मपत्नी सुनीता नामधेयस्य शिरिषट्लगोत्रोद्भवस्य बोण्डवंशोद्भवस्य भाग्यलक्ष्मी नामधेयस्य सहकुटुम्बस्य नवकुलगोत्रोद्भवस्य कासं वंशोद्भवस्य प्रवीण नामधेयस्य धर्मपत्नी सुनीता नामधेयस्य मिथुनकुलगोत्रोद्भवस्य सोमिशेट्टिवंशोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्नी सुगुणा नामधेयस्य नागुलवंशोद्भवस्य गिरिजालवंशोद्भवस्य सतीराजनामधेयस्य सहकुटुम्बस्य राजुलवंशोद्भवस्य पद्मिनी सञ्जय नायुडु नामधेयस्य पद्मिनी नामधेयस्य सहकुटुम्बस्य कौण्डिनसगोत्रोद्भवस्य केसना वंशोद्भवस्य भरत मृधुला नामधेयस्य धर्मपत्नी समेतस्य एनुगण्टिवंशोद्गोत्रोद्भवस्य वेङ्कटसायि नामधेयस्य सुरेश नामधेयस्य सहकुटुम्बस्य तुङ्गतुल्लगोत्रोद्भवस्य अभिलाष रेड्डी नामधेयस्य रोहिता नामधेयस्य सहकुटुम्बस्य सदृशी गोत्रोद्भवस्य कर्णाटिवंशोद्भवस्य बालराजनामधेयस्य धर्मपत्नी अर्चना नामधेयस्य सहकुटुम्बस्य तुङ्गतुल्लगोत्रोद्भवस्य वेङ्कटरमणारेड्डी नामधेयस्य धर्मपत्नी वनजा नामधेयस्य आरुट्लगोत्रोद्भवस्य कृष्णारेड्डी नामधेयस्य धर्मपत्नी अमृता नामधेयस्य सहकुटुम्बस्य याळकुलगोत्रोद्भवस्य सुभाष रेड्डी नामधेयस्य धर्मपत्नी विनोदा नामधेयस्य सहकुटुम्बस्य मारुट्लगोत्रोद्भवस्य लक्ष्मय्या नामधेयस्य धर्मपत्नी रत्नकुमारी नामधेयस्य सहकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रीरामबाबू नामधेयस्य धर्मपत्नी राणी नामधेयस्य कोडलगोत्रोद्भवस्य नरेश रेड्डी नामधेयस्य धर्मपत्नी उदयश्री नामधेयस्य ग्राडियोशेल गोत्रोद्भवस्य नाभूरि वंशोद्भवस्य नागराजु नामधेयस्य सुषमा नामधेयस्य धर्मपत्नी समेतस्य आरुट्लगोत्रोद्भवस्य कृष्णारेड्डी नामधेयस्य धर्मपत्नी अमृता नामधेयस्य पुण्यशिलगोत्रोद्भवस्य वीलकण्डवंशोद्भवस्य राजेश कुमार नामधेयस्य सहकुटुम्ब कुञ्जं वंशोद्भवस्य सौजन्या नामधेयस्य सकुटुम्बस्य वस्त्रकुलगोत्रोद्भवस्य कुञ्जं वंशोद्भवस्य नारायण नामधेयस्य धर्मपत्नी ज्योति नामधेयस्य वर्षल्लगोत्रोद्भवस्य नरेश रेड्डी नामधेयस्य धर्मपत्नी सुषमा नामधेयस्य नम्बिल्ला गोत्रोद्भवस्य नल्ला। वंशोद्भवस्य वेङ्कटराजेन्द्रनामधेयस्य धर्मपत्नी सुधानामधेयस्य सहकुटुम्बस्य वेन्नुकुलगोत्रोद्भवस्य गुण्डावंशोद्भवस्य प्रवीण कुमार नामधेयस्य धर्मपत्नी रूपा नामधेयस्य सहकुटुम्बस्य कौण्डिन्य महर्षिगोत्रोद्भवस्य श्रीनाथ नामधेयस्य प्रशान्ति नामधेयस्य धर्मपत्नी समेतस्य कौण्डिन्य महागोत्रोद्भवस्य जश्वन्त सागर नामधेयस्य ब्रह्मिणी नामधेयस्य धर्मपत्नी समेतस्य सहकुटुम्बस्य कुनुकुलगोत्रोद्भवस्य प्रेम सागर नामधेयस्य धर्मपत्नी स्वरूपा नामधेयस्य सहकुटुम्बस्य हरिशर्लगोत्रोद्भवस्य महेन्द्ररेड्डि नामधेयस्य धर्मपत्नी ललिता नामधेयस्य सहकुटुम्बस्य पुण्यशिलगोत्रोद्भवस्य गादेवंशोद्भवस्य रवीन्द्रनामधेयस्य धर्मपत्नी श्वेता नामधेयस्य श्रीतन् श्रीहान् नामधेयस्य सहकुटुम्बस्य वीरशिल्लगोत्रोद्भवस्य सोमित रेड्डि नामधेयस्य सकुटुम्बस्य कसबस गोत्रोद्भवस्य आश्रित नामधेयस्य श्रावण नामधेयस्य कौण्डिन्य महर्षिगोत्रोद्भवस्य तारक गौड नामधेयस्य रजनी नामधेयस्य सकुटुम्बस्य सिरसलगोत्रोद्भवस्य विजयलक्ष्मी नामधेयस्य सकुटुम्बस्य नाबिल्लगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी सत्यवाणी नामधेयस्य कौण्डिन्य गोत्रोद्भवस्य सुलोचनादेवी नामधेयस्य सहकुटुम्बस्य समस्त महती आश्रम नाना बालानां बालिकानां सहकुटुम्बस्य सपरिवारस्य सबान्धवस्य सभातृकस्य శాశ్వత బంధువర్గస్య. మిగతా ఎవరైతే పేరైతే ఇవ్వలేదో వారు కూడా ఈ రామనామ కోటిసార్ల జపం చేసిన వారిలో వారి వారి గోత్రాలు నామాలు ఇక్కడే ఇవ్వలేదు. వారు కూడా ఈ రామచంద్ర స్వామి వారికి సమర్పణాభావంతో నానా గోత్రోద్భవస్య నానా వంశోద్భవస్య నానా నామధేయస్య సమస్త భక్తజనానాం మనో అభీష్ట బల సిద్ధ్యర్థం. ఎవరైతే ఈ 30 మంది పేరు ఇచ్చారో వారి వారి కుటుంబ సభ్యులు వారు కూడా రామచంద్ర.